हरि हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे सप्तत्रिंशः सर्गः तप्यमाने तदा देवे सेन्द्राः साग्रिपुरोगमाः सेनापतिमभीप्सन्तः पितामहम् उपागमन् सुराः सर्वे भगवन्तम् पितामहम् प्रणिपत्य सुरा रामा सेन्द्राः पुरोगमाः येन सेनापतिर्देव दत्तो भगवता पुरा सा तपः परमास्थाय तप्यते स्म सहोमया यदत् अन्तरम् कार्यम् लोकानाम् हितकाम्यया संविधस्व विधानज्ञ त्वम् हि नः परमागतिः देवतानाम् वचः श्रुत्वा पितामहः सान्त्वयन् मधुरैर्वाक्यैर्त्रिदशानिदम् अब्रवीत्